अन्यः कोऽपि आगच्छति किम्? न जानामि महोदय। अस्तु, अस्माभिः तर्हि आरभ्यते। आं महोदय। अद्य तर्हि अस्माभिः रघुवंशमहाकाव्यं पठनीयमस्ति। तद् प्रथमसर्गः अस्माभिः पठ्यते। अस्मिन् मासे एव अस्माकं वर्गः भवति, इतः परस्मिन् मासे परीक्षा अस्ति। युष्माकं परीक्षा अस्ति खलु, अतः मन्ये अस्मिन् मासे एव वर्गः स्यात्, इतः परं सितम्बर मासात् वर्गः न भवेत् मन्ये। अतः अस्मिन् मासे यावत् पर्यन्तं भवति तावत् पर्यन्तं पश्यामः। रघुवंशमहाकाव्ये तत्र प्रथमसर्गे प्रायेण 95 श्लोकाः सन्ति। तर्हि कियत् भवति इति अहं सम्यक्तया वक्तुं न शक्नोमि। अस्मिन् मासे प्रायेण 40 श्लोकाः स्युः। अस्तु, अद्य पश्यामि कियत् भवति। अन्यः कोऽपि न आगच्छति चेत् पाठः आरभ्यते। आं महोदय। हम्म। तर्हि रघुवंशमहाकाव्यविषये किञ्चित् जानाति चेत् वदतु एकवारम्। रघुवंशमहाकाव्यं रघुवंशमहाकाव्यं कालिदासेन केन रचितम्? विरचितम्। आम्, महाकविना कालिदासेन विरचितम्। आं महोदय। अस्तु, तर्हि रघुवंशमहाकाव्यस्य कुत्र परिगणना भवति? लघुत्रय्याम् उत बृहत्त्रय्याम्? लघुत्रयम्। लघुत्रयी एवं लघुत्रय्यां केषाम् अन्तर्भावः ज्ञायते? रघुवंशं कुमारसम्भवम् ऋतु ऋतुसंहार न न, मेघदूतम्। मेघदूतम्। एवम् एतेषां त्रयाणां काव्यानां लघुत्रय्याम् अन्तर्भावः। बृहत्त्रय्यां नैषधचरितं किरातार्जुनीयं हम्म शिशुपालवधम्। त्रीणि महाकाव्यानि बृहत्त्रय्याम् अन्तर्भवन्ति। एवं लघुत्रय्याम् लघुत्रय्यां प्रामुख्यतां भजते रघुवंशमहाकाव्यम्। अस्मिन् महाकाव्ये प्रायेण 29 सर्गाः सन्ति मन्ये, एवं खलु? आम्। एवं 29 सर्गाः सन्ति। तत्र प्रथमसर्गः एव अस्माभिः प्रथमसर्गः एव बहुत्र पाठ्यत्वेन तिष्ठति। अतः सर्गस्य एव केचन श्लोकाः अस्माभिः पठ्यन्ते। तत्र प्रथमसर्गस्य नाम किमस्ति इति ज्ञायते किम्? वसिष्ठाश्रम अभिगमनम्। एवं वसिष्ठाश्रम अभिगमनम् इति प्रथमसर्गस्य नाम अस्ति। प्रथमसर्गे मया उक्तं 95 श्लोकाः सन्ति। सम्पूर्णेऽपि रघुवंशमहाकाव्ये अनुष्टुप् छन्दसि एव श्लोकाः, क्षम्यताम्, एवम् अनुष्टुप् श्लोकाः सन्ति। सर्गस्य अन्तिमश्लोकः केवलं भिन्नेन छन्दसा विद्यते। तत्र प्रथमसर्गस्य अन्तिमश्लोकः अस्ति नृपतिना सपर्णशाला मध्यस्य इत्यादि श्लोकः। अयं श्लोकः प्रहर्षिणी इति छन्दसि विद्यते।
प्रहर्षिणी इति एकः एकं छन्दः विद्यते, तस्मिन् छन्दसि अयं श्लोकः अस्ति। एवं तत्र महाकाव्ये नियमः अस्ति यत् अन्तिमश्लोकः भिन्न छन्दसि स्यात् इति नियमः अस्ति। अतः एव प्रति सर्गम् अन्तिमश्लोकः भिन्नेन छन्दसा भवति इति वैशिष्ट्यमस्ति। अत्र अस्माकम् आदौ प्रथमश्लोकः अस्ति वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्ते इति। ग्रन्थस्य विषये सर्वे जानन्ति प्रायेण, अतः तत्र विस्तारः न क्रियते, साक्षात् ग्रन्थे प्रवेशः भवति। तर्हि प्रथमश्लोकः अस्ति कः? वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अयमस्ति प्रथमः श्लोकः। अस्माकं शिष्टसम्प्रदायः अस्ति ग्रन्थादौ शुभकार्यारम्भे एव, केवलं न ग्रन्थादौ अपितु शुभकार्यारम्भे एव मङ्गलाचरणं क्रियते। किमपि मङ्गलं क्रियते, तद् मङ्गलं बहुधा भवति। नमस्क्रियात्मकं भवति, पुण्यं कर्म, शुद्धोच्चारणं सर्वमपि मङ्गलाय भवति। दानम् एतत् सर्वमपि मङ्गलाय भवति। केवलं श्लोकलेखनं नाम मङ्गलाचरणम् इति नास्ति। अस्तु, तर्हि मङ्गलाचरणं नाम किमपि मङ्गलं कार्यं, तत् मङ्गलं कार्येण तेन मङ्गलेन कार्येण किमपि कार्यम् आरभ्यते। शुभकार्यारम्भः मङ्गलाचरणेन भवति। तच्च मङ्गलं ग्रन्थे किमर्थं लिख्यते इति चेत् शिष्यशिक्षायै, भाविकाले शिष्याः अपि एवम् आचरेयुः इति धिया ग्रन्थकृद्भिः स्वग्रन्थे एव मङ्गलाचरणं ग्रन्थनिबद्धि क्रियते। अवगम्यते? एवमेव महाकवि कालिदासः स्वकीय रघुवंशाख्ये महाकाव्ये आदौ एव मङ्गलम् आचरयन् इमं श्लोकं ग्रन्थनिबद्धि करोति। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्ते जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति। अनेन श्लोकेन जगतः पितरौ पार्वती परमेश्वरौ विद्यते। तत्र पार्वती परमेश्वरयोः किञ्चित् विशेषणमस्ति। किं? वागर्थौ इव सम्पृक्तौ पार्वती परमेश्वरौ। वागर्थाविव सम्पृक्तौ, वागर्थाविव। तर्हि अन्वयः कथं भवति? वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वागर्थ प्रतिपत्तये अहं वन्दे, अहं कालिदासः वन्दे इति अन्वयः। तत्र पार्वती परमेश्वरौ इत्यस्यैव विशेषणमस्ति वागर्थाविव सम्पृक्तौ। तत्र वागर्थाविव इति एकं पदमस्ति, वागर्थाविव इति एकं पदमस्ति, सम्पृक्तौ इति अपरं पदमस्ति। एतद् वागर्थाविव सम्पृक्तौ इति च एतच्च पार्वती परमेश्वरौ इत्यस्य विशेषणं। सम्पृक्तौ इत्यस्य संयुक्तौ इत्यर्थः, सम्पृक्तौ इत्यस्य संयुक्तौ इत्यर्थः। वागर्थाविव इत्यत्र वाक्च अर्थश्च इति वागर्थौ, वागर्थौ इव इति वागर्थाविव। अत्र आदौ वाक्च अर्थश्च इति वागर्थौ इत्यत्र इतरेतरयोगद्वन्द्वः अस्ति। ततश्च वागर्थौ इव इति वागर्थाविव इत्यत्र सुप्सुपसमासः अस्ति। तत्र एकं वार्तिकमस्ति, सहसुप इति सूत्रे एकं वार्तिकमस्ति, इवेन समास विभक्त्यलोपश्च इति। तस्य कः अर्थः? तत्र उच्यते इव शब्देन सह सुबन्तस्य समासः भवति। किञ्च समासे सति अस्माभिः दृष्टमस्ति समासे किं भवति? समाससंज्ञायाः अनन्तरं समासः कदा भवति? पदयोः भवति। समासः पदविधिः इति उच्यते इति ज्ञायते। समासः पदविधिः इति उच्यते। एवं पदविधौ पदानामेव विधिः पदविधिः, पदयोः विधिर्वा पदस्य विधिर्वा।
तत्र पदस्य विधिः भवति चेत् तत्र पदं नाम सुबन्तं तिङन्तं वा, तत्र सुबन्तपदस्यैव समासः भवति इति समासे पदं तिष्ठति, अतः तत्र सुपः लुक् भवति। समाससंज्ञायाः अनन्तरं समास अवयवस्य सुपः लुक् भवति। परन्तु इवेन समासः विभक्त्यलोपश्च इति वार्तिकेन इव शब्देन सह समासः भवति, परन्तु समासे सति यः विभक्तिलोपः प्राप्तः आसीत् सः लोपः न भवति। एवं अत्र वाक्च अर्थश्च इति वागर्थौ इव इति वागर्थाविव एवमस्ति। तर्हि वागर्थौ इव, अत्र इव शब्देन सह वागर्थौ इति सुबन्तस्य समासः जातः। समासे सति प्रक्रियायां विभक्तिलोपः प्राप्तः, परन्तु अनेनैव वार्तिकेन किमुक्तमस्ति, विभक्त्यलोपश्च, विभक्तेः लोपः न भवति, विभक्तेः अलोपः भवति, अतः अत्र लुक् न भवति। सन्धिकार्येण वागर्था विव, अत्र वागर्थौ इव इति आसीत्, एचो यवायावः इति एकं सूत्रमस्ति, तेन इति ज्ञायते युष्माभिः, अहं मन्ये ज्ञायते खलु? एवं तत्र एचो यवायावः इत्यनेन ओकारस्य स्थाने अपादेशः भवति, ततश्च वागर्थाविव इति भवति। अधुना वागर्थाविव इति सम्पूर्णमपि एतत् पदम् अव्ययमस्ति। एतत् अव्ययमस्ति इति अस्माभिः ध्येयम्। कुतः अव्ययम् इति भवति? समासादनन्तरं विभक्तिः आगच्छति खलु, तर्हि समासादनन्तरं यद्यपि विभक्तिरागच्छति, परन्तु अव्ययप्रकरणे तत्र तदन्तविधिः स्वीकृता अस्ति। अव्ययप्रकरणे मया किञ्चित् विस्तारेण उच्यते, नावगम्यते चेत् कथयतु। एवं तत्र अव्ययप्रकरणे तदन्तविधिः स्वीकृतमस्ति, अत एव अव्ययप्रकरणे ये शब्दाः पठिताः तेषां तु अव्ययसंज्ञा भवति, तदन्तस्यापि अव्ययसंज्ञा भवति इति नियमात् इति सम्पूर्णसमुदायस्यापि अव्ययत्वं सिद्ध्यति। अव्ययत्वं सिद्ध्यति चेत् अव्ययात् परस्य आगतस्य सुपः अव्ययादाप्सुपः इति सूत्रेण लोपः भवति, ततश्च वागर्थाविव इति सम्पूर्णं पदं सुबन्तं भवति इति एतावत्पर्यन्तम् अवगतम्? तर्हि वागर्थाविव सम्पृक्तो नाम वागर्थौ इव सम्पृक्तो नाम वाक् नाम शब्दः, अर्थ नाम अर्थः इति वागर्थयोः किञ्च शब्दार्थयोः अस्ति कश्चित् सम्बन्धः, स च अनादिः नित्यः। शब्दार्थयोः यः सम्बन्धः अस्ति सः अनादिः नित्यः अस्ति। एवं नित्य शब्दार्थ सिद्धे शब्दार्थ सम्बन्धे इति महाभाष्ये अस्ति वार्तिकम् एकं, कात्यायनस्य इदमेव आद्यं वार्तिकम् अस्ति सिद्धे शब्दार्थ सम्बन्धे। सिद्धे नाम सिद्ध शब्दस्य नित्यपर्यायवाचित इति भाष्यकारेण अग्रे उक्तम् अस्ति। शक्ष्यामि चैनं नित्यपर्यायतया व्याख्यातुम् इति सिद्ध शब्दः एव उपात्तः इति तत्र काचित् पङ्क्तिः अस्ति। तर्हि सिद्धपदस्य अपि तत्र नित्यः इत्यर्थः, नाम नित्ये सिद्धे शब्दार्थ सम्बन्धे इति तत्र केनचित् प्रश्नः कृतः यत् सिद्ध शब्दस्य नित्यः इत्यर्थः, तर्हि सिद्धे शब्दार्थ सम्बन्धे इति अनुक्त्वा तत्र नित्य शब्दार्थ सम्बन्ध इत्येव उच्यताम्। तथा चेत् सिद्धपदस्य कः अर्थः इत्यत्र सन्देहः न स्यात् इति केनचित् उक्तं। तदा भाष्यकारेण इदम् उक्तं यत् सिद्धशब्दः नित्यपर्यायवाची अस्ति, अपि च नित्यपर्यायवाचितया एनं सिद्धशब्दं व्याख्यातुं शक्नोमि इत्यतः सिद्धशब्दः एव प्रयुक्तः, न तु नित्यशब्दः। कथं सिद्धशब्दः प्रयुक्तः भगवता कात्यायनेन इति चेत् मङ्गलार्थम्। एतत् तत्र व्याख्यानं महाभाष्ये आदौ बष्पसान्निके अस्ति। तर्हि अपि च मीमांसासूत्रमपि अस्ति। शब्दार्थसम्बन्ध इति मीमांसासूत्रम् अस्ति, सूत्रम् अहं सम्प्रति न स्मरामि। नित्यशब्दार्थसम्बन्ध इत्येव अस्ति मन्ये।
नित्यः शब्दार्थसम्बन्धः इति अस्ति। तेन शब्दार्थयोः यः सम्बन्धः सः नित्यः अनादिः इति उच्यते। एवं स्वरौ सम्पृक्तौ संयुक्तौ किमिव इति चेत् वागर्थाविव। वागर्थयोः शब्दार्थयोः सम्बन्धः यथा नित्यः अनादिः तथा जगतः पित्रोः पार्वती परमेश्वरयोः सम्बन्धः नित्यः अस्ति अनादिः अस्ति। तयोः दाम्पत्यम् अनादिः अस्ति इति अत्र ध्वनितं भवति। तर्हि वागर्था इव सम्पृक्तौ पार्वती परमेश्वरौ वन्दे। तो पुनः कीदृशौ इति चेत् जगतः पितरौ, सम्पूर्णस्य चराचरात्मकस्य जगतः पितरौ, माता पितरौ तौ वन्दे। पार्वती परमेश्वरौ इत्यत्र द्वितीया द्विवचनमस्ति। जगतः पितरौ इत्यत्रापि द्वितीया द्विवचनमस्ति। सम्पृक्तौ इत्यत्रापि द्वितीया द्विवचनमस्ति। भागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वन्दे इति अस्य श्लोकस्य अर्थः। किमर्थं वन्दे इति चेत् वागर्थ प्रतिपत्तये। वाक्च अर्थश्चेति वागर्थौ तयोः प्रतिपत्तिः नाम ज्ञानम्। वागर्थयोः प्रतिपत्तिः इति वागर्थ प्रतिपत्तिः तस्मै वागर्थ प्रतिपत्तये। वागर्थ ज्ञानाय अवगतम्। वागर्थ ज्ञानाय शब्दार्थ ज्ञानाय जगतः पितरौ पार्वती परमेश्वरौ वन्दे इति श्लोकस्य सामान्यः अर्थः। पार्वती परमेश्वर इत्यत्रापि पार्वती च परमेश्वरश्च इति पार्वती परमेश्वरौ। अत्र प्रश्नः स्यात् पार्वती शब्दस्य कुतः आदिनिपातः। द्वन्द्वसमासे पूर्वनिपातविषये काचित् चर्चा विद्यते। समासे कस्य पदस्य आदौ प्रयोगः भवति। इति चेत् तत्र परमेश्वर शब्दः बहुवाच् घटितः अस्ति। तदपेक्षया अल्पाच् घटितस्य पदस्य आदौ प्रयोगः भवति इति अस्ति। अपि च पार्वती माता अस्ति, अतः मातुः पितृपक्षे अधिकः सम्मानः अस्ति। अतएव आदौ प्रयोगः इत्यपि वक्तुं शक्यते। द्वन्द्वसमासे किं भवति? अल्पाच् घटितस्य पदस्य पूर्वप्रयोगः भवति। तत्र बहवः नियमाः सन्ति। अपि च यः श्रेष्ठः भवति तस्यापि पूर्वनिपातः भवति। कृष्णार्जुनौ इत्यत्र तत्रापि अल्पाच्तरमिति अल्पाच्त्वम् अस्ति। परन्तु अत्र मातुः पार्वती इत्यत्र मातुः स्मृत्यादिषु उक्तमस्ति। मातुः स्थानं पितृअपेक्षया अधिकमस्ति इत्यतः पितुः अपेक्षया माता गरीयसी इति उच्यते। अतएव पार्वती इति पदस्य आदिप्रयोगः पार्वती परमेश्वरौ इति भवति। श्लोकार्थः अवगतः? आम् महोदय। वक्तुं शक्यते? आम्। उच्यतां तर्हि। वागर्थौ इव शब्दार्थौ इव संयुक्तौ पार्वती परमेश्वरौ वागर्थ प्रतिपत्तये वागर्थयोः ज्ञानाय जगतः पितरौ पार्वती परमेश्वरौ वन्दे। कालिदासेन वन्द्यते पार्वती परमेश्वरौ। कालिदासः वन्दते। अहं कालिदासः वन्दे। वन्दे इति उत्तमपुरुषैकवचने अस्ति। महोदय, पार्वती परमेश्वरौ कालिदासेन वन्द्यते। वन्द्येते। वन्द्यते। लुट् प्रत्यय आम्। एतद् वाक्यं लिखामश्चेत् एवं अन्वयेन तदा किं कथं भवति?
वन्दे एवं वाक्यं सिद्ध्यति अत्र। अस्य इदं वाक्यं कर्मणि कर्तुं शक्यते। आम् महोदय। कुर्वन्तु, करोतु कर्मणि। बाग बागार्थमिव हम्म सम्पृक्तौ जगतः हम्म पितरौ पार्वती परमेश्वरौ बागार्थ प्रतिपत्तये महाकविना कालिदासेन वन्द्यते। हम्म वन्द्येते। लुट् प्रत्ययान्ततया प्रयोगः कर्तुं शक्यते। आम् महोदय। उच्यतां तर्हि। बा- अ, एकं क्षणं महोदय। हम्म अत्र कालिदासः इति स्थाप्यते। अ, अत्र तु अहम् इति भवेत्। अत्र अहमिति कर्तृपदमस्ति। अहं हम्म बागार्थ बागार्थयोः इव सम्पृक्तयोः वागर्थाविव वागर्थाविव बागार्थ वागर्थैः इव इति पदम् सम्पृक्तौ एतदेकमेव पदमस्ति। एतत् एकमेव पदमस्ति, अव्ययपदमस्ति अपि च। तर्हि अहं अस्य बागार्थ इव परिवर्तनं न भवति। सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ बागार्थस्य ज्ञानाय वन्दनं वागर्थस्य ज्ञानाय अत्र अस्ति। बागार्थ प्रतिपत्तये हम्म वन्दनं करोमि। कः प्रमादः कृतः कयापि वक्तुं शक्यते। पार्वती परमेश्वरयोः वन्दनं करोमि। बन्दनु केवलं एव। बन्दनु वन्दनं करोमि। करोमि। अधुना सम्यक् अस्ति एतद् वाक्यम्। अहं बागार्थ इव सम्पृक्तौ जगतः पितरः पार्वती परमेश्वरयोः बागार्थ प्रतिपत्तये एतद् वन्दनं वाक्यं सम्यक् करोमि। अस्ति किम्? एतद् वाक्यं सम्यक् अस्ति। न कः प्रमादः अस्ति? अस्य विशेषणं किं किम् अस्ति इति द्रष्टव्यम्। अत्र विशेष्य परिवर्तनं भवति चेत् विशेषणे तु सुतरां परिवर्तनं भवति इति तु ज्ञायते। तत्र विशेष्य अहं परिवर्तनं जातं चेत् विशेषणे तु परिवर्तनं भवति। विशेषणं किम् अस्ति? जगतः पितरौ इति विशेषणम् अस्ति। वागर्थौ इव सम्पृक्तौ। तर्हि वागर्थौ इत्यत्र तु परिवर्तनं न भवति, जगतः इत्यत्रापि न भवति। अत्र भवति, अत्र भवति। तर्हि अत्र किं कृतमस्ति? षष्ठी द्विवचनं कृतमस्ति चेत् अत्रापि षष्ठी द्विवचनं स्यात्। सम्पृक्तयोः जगतः पित्रोः पितरयोः पित्रोः पार्वती परमेश्वरयोः वागर्थ प्रतिपत्तये वन्दनं करोमि। अस्तु, एतदेव वाक्यं क्षत्रिप्रत्ययेन कर्तुं शक्यते। क्षत्रिप्रत्ययः अत्र भवति किम्? एतद् वाक्यं क्षत्रिप्रत्ययान्ततया परिवर्तनीयमस्ति। शक्यते?
परीक्षायाम् एवमेव प्रश्नः भवति। त्रिप्रत्यन्तरूपं किं भवति? बन् चिन्तयन्तु कथं करणीयमिति तु उक्तमासीत्। अत्र शत्रुप्रत्ययः आदौ भवति न वा इति क्रमशः के नियमाः सन्ति इति चिन्त्यताम्। के तत्र नियमाः इति चिन्त्यन्ताम् आदौ। आदौ किम् उक्तमासीत्? शत्रुप्रत्ययः कुत्र भवति इति उक्तमासीत्। कुत्र भवति शत्रुप्रत्ययः यदा आगच्छति तदा सः किं पश्यति? कण्टिन्यूस् टेन्स्। तत् नास्ति। तदुक्तमासीत् वा? सः शत्रुप्रत्ययस्य जन्म भारतवर्षे अस्ति चेत् आङ्ग्लभाषां सः न जानाति। वर्तमान कालार्थे लट् प्रत्यय अर्थे शत्रु प्रत्यय है। आदौ सः किं पश्यति? सः तु लटः स्थाने भवति, परन्तु आदौ किं सः पश्यति? आगत्य तत्र गत्वा किं पश्यति? यदा शत्रुप्रत्ययः आगच्छति अधुना सः वन्दे इति दृष्टवान्, तर्हि अधुना परस्मैपद धातु। एवं शत्रुप्रत्ययः परस्मैपदिनः धातोः भवति। अत्र परस्मैपदी वन्दनं करोमि इत्यत्र न भवति। अत्र न, इदं मूलं वाक्यमस्ति। मूलवाक्यादेव परिवर्तनं करणीयमस्ति। अस्मात् वाक्यात् परिवर्तनं न करणीयम्। एतत् मूलवाक्यमस्ति, अस्यैव वाक्यस्य परिवर्तनं भवति। अस्तु, तर्हि एवम् अत्र परिवर्तनीयम् अस्ति। तर्हि अत्र शत्रुप्रत्ययस्तु न भवति, यतोहि वन्दे इति आत्मनेपदी धातुः अस्ति। तर्हि आत्मनेपदी भवति चेत् किं कः नियमः अस्ति इति संयोज्य कुर्वन्तु। सरल एव अस्ति। बन्धन भवति वा? बन्धनस्य आनस् प्रत्यय भवति बन्द्यमान बन्ध महोदय। न भवति। शानच् प्रत्ययः भवति चेत् कथं? शानच् प्रत्यये अपि तत्र भेदद्वयमस्ति। कर्तरि शानच् प्रत्ययः, कर्मणि शानच् प्रत्ययः। मया उक्तमासीत्, मध्ये यकारः अस्ति चेत् तत्र कर्मणि शानच् भवति। यकारः नास्ति चेत् एवं तत्र नियमः एवं सूक्ष्मतया उक्ताः आसन्। वन्द्यमानः अस्ति। कथं वन्द्यमानः अत्र भवति? अस्य वाक्यस्य परिवर्तनाय उक्तमस्ति वा? अत्र भवति चेत् वन्द्यमानो एवं किमपि स्यात्, परन्तु अस्य वाक्यस्य परिवर्तनम्। अत्र शानच् प्रत्ययः न भवति, क्षम्यतां, शत्रुप्रत्ययः न भवति, शानच् प्रत्ययः भवति। तर्हि शानच् प्रत्ययः भवति चेत् धातुः अस्ति वन्दे इति, नाम लट् लकारे अस्ति, बन्त् इति धातुः अस्ति इति चिन्त्यताम्। तर्हि धातोः कथं शानच् प्रत्ययस्य रूपम् आनेयमस्ति इति उक्तमासीत्। किं द्रष्टव्यम् आदौ? अते अति इति उक्तमासीत् खलु। अते अस्ति चेत् एवं भवति, अति अस्ति चेत् एवं भवति। महोदय पुनः एकवारं वदतु, शानच् प्रत्ययस्य व्यवहारं कथं कर्तुं शक्यते? वारत्रयम् एव अस्मिन् पाठ्यक्रमे एव वारत्रयम् उक्तमस्ति। इतः पूर्वमपि जातमासीत् पूर्वस्मिन् सत्रे। विस्तरेण न अभवत् महोदय। आजीवनं शत्रुशानच् प्रत्यये एव स्थातव्यं किम्? पुस्तिकायां नियमाः लिखिताः,
हम्म पुस्तिकायां नियमाः लिखिताः किम्? पश्यामि महोदय। हम्म परस्मिन् गुरुवासरेपि ममैव वर्गः भवेत्। तस्मिन् वर्गे कयाचित् शत्रुशानच् प्रत्ययविषये लिट् प्रत्ययविषये जातमस्ति। क्तवतु प्रत्ययविषये अपि च तर्हि निष्ठाप्रत्ययविषये अपि च सत्प्रत्ययविषये दृष्ट्वा गन्तव्यम्। अहं पृच्छामि। न आते अवगतम्? अस्ति आत्मनेपदी आते धातुः अस्ति तर्हि मान इति जोगः भवति। मान इत्यस्य योगः भवति। सेवते तर्हि बन्ध सेवमान। इत्यस्य एवं नाम प्रथमपुरुष बहुवचने रूपं द्रष्टव्यं। वन्दते, वन्देते, वन्दन्ते, वन्दन्ते। तर्हि वन्दमान इति भवति। तर्हि आम्। तर्हि वन्दमान इति बन्धमानौ कथं वन्दमानौ इति कथं? कर्तरि अस्ति चेत् कर्तुः विशेषणं भवति। तर्हि अहं वन्दमानः अस्मि। आम्। एवं वागर्थो विव संपृक्तो जगतः पितरो पार्वती परमेश्वरो वागर्थ प्रतिपत्तये वन्दमानः अस्मि। मानः अस्मि। अस्तु तर्हि अस्य वाक्यस्य परिवर्तनम् अत्रापि षणस् प्रत्ययः भवति। अत्र कथं षणस् प्रत्यये कथं रूपं भवति? उच्यताम्। अत्र षणस् प्रत्ययः भवति चेत् कर्मणि षणस् भवति। कर्मणि षणस् कथं भवति? वन्द्यमान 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 आम् प्रातिपदिकं तत् जातं। वाक्यप्रयोगः कथं भवति? वन्द्य मानौ तर्हि सम्पूर्णं वाक्यं किं भवति? वागर्थ इव सम्पृक्तौ जगतः पितरौ पार्वती हम्म, परमेश्वरौ वागर्थ प्रतिपत्तये वन्द्यमानौ कालिदासेन। वन्द्यमानौ स्तः। हाँ, वन्द्यमानौ स्तः कालिदासेन। स्तः। अत्र अधुना स्तः कालिदासेन मया कालिदासेन इति मास्तु। अस्तु अत्र सम्पृक्तौ इत्यत्र अस्मिन् वाक्ये सम्पृक्तौ इत्यत्र का विभक्ति अस्ति? पितरौ इत्यत्र का विभक्ति अस्ति? अपि च पार्वती परमेश्वर इत्यत्र का विभक्ति अस्ति? प्रथमा एकवचनम् अस्ति अत्र। प्रथमा न, एकवचनं न द्विवचनं। द्विवचनम्। एवं द्विवचनं। प्रथमान्तमस्ति। अत्र प्रथमान्तमस्ति। एवं तर्हि क्षत्रिप्रत्यय षणच प्रत्यय विषये एवम् अस्ति। अधुना इदमेव वाक्यं क्तप्रत्ययान्ततयापि विपरिणमयितुं शक्यते। तर्हि क्तप्रत्ययः भवति चेत् क्तप्रत्ययेन बन्धातोः प्रत्ययेन बन्दित इति प्रातिपदिकं निष्पद्यते। बन्दित। तर्हि वाक्ये कथं प्रयोगः भवति इति कर्तुं शक्यते। সবটা একই থাকবে। বাগার্থ বিভৌ সম্পৃক্ত জগতঃ পিতরৌ পার্বতী পরমেশ্বরৌ বাগার্থ প্রতিপত্তয়ে
वन्दितौ कालिदासेन मया एवं कालिदासेन। एवं वन्दितौ। तवतु प्रत्ययः भवति चेत् वन्दितवान् कालिदासः। वन्दितवान् वान् कालिदासः। कालिदासः। एवं वन्दितवान् कालिदासः। तर्हि अपि च लुट् प्रत्ययस्य यदा प्रयोगः क्रियते तदा पूर्ववाक्ये नाम यस्मात् वाक्यात् परिवर्तनं क्रियते तस्मिन् वाक्ये यत् कर्म अस्ति तादृश कर्मवाचकात् प्रातिपदिकात् षष्ठी विभक्ति भवति। अवगतम्? लुट् प्रत्यय न केवलं लुट् प्रत्यय अपि च कृदन्त प्रत्यय विषये यदा योगः इति उच्यते तर्हि क्षत्रि प्रत्ययस्य योगः अवगतम्? कृदन्त प्रत्यय योगे यत् कर्म अस्ति तत्र षष्ठी विभक्ति भवति। एतदेव वाक्यं तव्य प्रत्ययेन अनियर प्रत्ययेन परिवर्तयितुं शक्यते पुनः। वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वर वागर्थ प्रतिपत्तये वन्दनीयौ भवति न वा? वन्दनीयौ। अत्र पितरौ इत्यत्र का विभक्ति अस्ति? प्रथमा। एतदेव यत् प्रत्ययेन अपि कर्तुं शक्यते। यत् प्रत्ययेन किं भवति? वन्द्यौ। तर्हि एकमेव वाक्यं तस्य 1 2 3 4 5 6 7 8 एवं 11 12 प्रकारतया परिवर्तयितुं शक्यते एकस्यैव वाक्यस्य। अस्तु, द्वितीयः श्लोकः अस्ति क्वसूर्य प्रभवो वंशः क्वचाल्प विषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपे नास्मि सागरम्। सन्धिच्छेदः कर्तुं शक्यते? आम् उच्यतां तर्हि अस्मिन् क्व श्लोके कः? आम्, क्व सूर्य प्रभव वंशः क्व सूर्य इति च पृथक् पदम् अस्ति वा? सूर्य इति पृथक् पदं नास्ति, सूर्य प्रभवः इति एकमेव पदम् अस्ति। तर्हि सन्धिच्छेदः यदा भवति तदा इति उच्यते, सन्धिच्छेदः एव पदच्छेदः। च तर्हि अत्र क्व इति अल्पविषया एवं एवं च अल्पविषया मतिः तितिक्षुः हम्म दुस्तरं हम्म मोहात् हम्म उडुपेन हम्म अस्मि सागरम्। एवं क्व सूर्य प्रभवो वंशः क्वचाल्प विषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपे नास्मि सागरम्। अनेन श्लोकेन कालिदासः स्वकीयम् असामर्थ्यं प्रकटयति। असामर्थ्यं नाम असामर्थ्यं न वस्तुतः निरहङ्कारतायाः परिचयं ददाति। निरहङ्कारतायाः परिचयं ददाति। अत्र उच्यते किं? क्व सूर्य प्रभवः वंशः क्व चाल्प विषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपे नास्मि सागरम् इति यथाक्रमम् अन्वयः। क्व इति किं शब्दात्
सप्तम्य अर्थे क्व इति आदेशः भवति, नाम क्व इति इत्येव रूपं भवति, तस्य अर्थः कुत्र। वस्तुतः कुत्र इति शब्दस्य प्रयोगः भाष्यकारेण क्वापि न कृतः। अतः एव वैयाकरणैकदेशिनः मन्यन्ते यत् कुत्र इति पदस्य प्रयोगः न करणीयः, तत्स्थाने क्व इति पदस्य प्रयोगः कर्तव्यः। अन्ये च अन्यथा चिन्तयन्ति, ते वदन्ति कुत्र इत्यस्यापि प्रयोगः भवति, क्व इत्यस्यापि प्रयोगः भवति। परन्तु कुत्र इत्यस्य प्रयोगः सभायां बहुत्र एवं दूषितमस्ति। कुत्र इति शब्दः साधु इति उच्यते, परन्तु भाषायां तथा दृश्यते, अतः सर्वे व्यवहरन्ति। क्व इत्यस्य कुत्र इत्यर्थः। क्व नाम क्व पदस्य कुत्र इत्यनयोः अस्ति कश्चित् सूक्ष्मः भेदः। कुत्र इति चेत् अस्माभिः ज्ञायते यत् स्थलं, तत्र तादृशस्थलविषये कुत्र इति उच्यते। क्व इति पदञ्च यादृशस्थलविषये अस्माकम् अधिकरणविषयक ज्ञानम् अस्माकं नास्ति एव। तादृश अधिकरणतां बोधयितुं क्व इत्यस्य प्रयोगः भवति। यथा क्व त्वं, क्व च अहं, মানে কোথায় তুমি, কোথায় আর আমি, एतावत् स्थले क्व इत्यस्य भवति। अतएव तत्र कालिदासेन उच्यते क्व सूर्यप्रभवो वंशः। सूर्यप्रभवः, सूर्यात् प्रभवः जातः प्रादुर्भूतः वंशः कुलम्। तादृशः वंशः, तादृशं कुलं सूर्यप्रभवः इत्युच्यते। रामादयः सूर्यवंशीयाः इत्युच्यन्ते। अतः सूर्यप्रभवः वंशः क्व च मम अल्पविषया मतिः। अल्पः विषयः यस्याः मतेः सा अल्पविषया मतिः, लघुविषया मतिः। मम च अल्पविषया मतिः क्व इति सूर्यप्रभव वंशस्य, रामवंशस्य, रामकुलस्य, रघुवंशस्य अपि च मम मतेः महदन्तरमस्ति। मध्ये महान् अन्तरालः विद्यते। नाम सूर्यप्रभवः वंशः, रामवंशः, रघुवंशः मदीय ज्ञानागोचरः, मम ज्ञानस्य विषयः एव न इति अत्र तात्पर्यम्। एवं तादृशसामर्थ्येन मया रघुवंश महाकाव्यं लिखितुम् उत्साहते। एतच्च उडुपेन मोहात् उडुपेन तितिर्षुः दुस्तरं सागरम् उडुपेन तितिर्षुः इव अस्मि। यथा महतः सागरस्य पारम् उडुपेन, उडुप नाम लघुनौका, तादृश्या नौकया तरणं भवितुं नार्हति, तद्वत् मम अल्पया बुद्ध्या रघुवंश नामक महाकाव्य रचना भवितुं नार्हति। तथापि मोहात् नाम अज्ञानात् अहं तादृशं समुद्रं सागरं तितिर्षुः अस्मि, तरितुम् इच्छुः अस्मि। अवगतम्? क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपे नास्मि सागरम्। तर्हि एतदपि एवं वाक्यं उत्तरार्धं त्यक्त्वा पूर्वार्धं त्यक्त्वा उत्तरार्धस्य एवं वाक्यं भवितुमर्हति यत् उडुपेन दुस्तरं सागरं मोहात् उडुपेन तितिर्षुः अस्मि इति वाक्यं भवति चेत्
अत्रापि एवं परिवर्तनं भवितुम् अर्हति। तर्हि एतद् वाक्यं कर्मणि कथं किं भवति? क्व सूर्यप्रभवो वंशः। एकं वाक्यमस्ति, एतद् वाक्यमस्ति दुस्तरं सागरं मोहात् उडुपेन तितिर्षुः अस्मि। सागरं तु क्लिप्लिङ्गं पदं क्लिप्लिङ्गमस्ति सागरः अत्र। पुंसि अस्ति। दुस्तरं पुंसि वा? तस्य विशेषणम् अस्ति। तर्हि विशेषस्य यल्लिङ्गं यद् वचनं या च विभक्तिः तदेव सर्वं विशेषणे भवति। दुस्तरः सागरः मोहात् उडुपेन तितिर्षुना अस्मि भूयते। अत्र अस्मि इति क्रियापदमस्ति, तत् अकर्मक धातुः अस्ति। अस् इति अकर्मक धातुः अस्ति। तदा दुस्तरं सागरम् इत्यस्य परिवर्तनं भवति किम्? एतत्तु तितिर्षुः इत्यस्य विशेषणम् अस्ति, इत्यत्र कर्म अस्ति। दुस्तरं सागरं भवति वा? एवं दुस्तरं सागरं मोहात् उडुपेन तितिर्षुना मया भूयते। ततः परं किम् आसीत्? कर्मणि जातं लुट् प्रत्ययेन। लुट् प्रत्ययः अत्र न भवति, क्षत्रि प्रत्ययः। तितिर्षु इत्यत्र क्षत्रिप्रत्ययस्य रूपं किं भवति? तितिर्षु इति स्वयमेव सुबन्तम् अस्ति, अत्र क्षत्रि प्रत्ययस्तु न भवति। आमामाम्। क्षत्रिपते दुस्तरं सागरं मोहात् उडुपेन तितिर्षुः भवन् कालिदासः। भवन् कालिदासः। एवं दुस्तरं सागरं मोहात् उडुपेन तितिर्षुः भवन् कालिदासः। एवं ततः परं कर्मणि शनच् कर्मणि वस्तुतः न भवति। अस्तु, अत्र अस् धातुः अस्ति, तथा काठिन्यं नास्ति, एतत् मास्तु। परस्मिन् परश्लोकं पश्यामः। अतः परं कः अस्ति श्लोकः? मन्दः कवियशः पार्थी गमिष्याम्युपहास्यतां प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः। सन्धिच्छेदः कः अस्ति? उच्यतां तर्हि। गमिष्यामि उपहास्यतां
लोभात् मंदः कवियशः पार्थी गमिष्यामि उपहास्यताम् प्रांशुलभ्य फले लोभात् उद्बाहु उद्बाहुः इव इव ভ্রমণः। হুম, তাহলে অন্বয় কিরকম আছে? মন্দः কবিয়শঃ পার্থী উপহাস্যতাম গমিষ্যামি প্রাংশুলভ্য ফলে লোভাদ উদ্বাহুরিব বামনः উদ্বাহুরিব বামনः। ঠিক আছে, কি বলা? মন্দः पदस्य मूढः इत्यर्थः। मन्दः इति पदस्य मूढः इत्यर्थः। कवेः यशः इति कवियशः यशस् प्रातिपदिक तार प्रथम एकवचने यशः कवियशः कवियशः प्रार्थयते इति तच्छीलम् इत्यर्थे ताच्छील्यार्थे णिनि प्रत्ययेन प्रार्थी इति रूपं भवति समासे कवियशः प्रार्थी इति एकमेव सुबन्तं पदम्। मन्दः मूढः सन् कवियशः यशः प्रार्थी उपहास्यतां गमिष्यामि उपहास्यताम् उपहास्य पात्रतां गमिष्यामि भवामि। किमिव इति चेत् प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः उद्बाहुः वामनः इव उपहास्यतां गमिष्यामि। किमुच्यते? प्रांशुलभ्ये फले लोभात् उद्बाहुः वामनः इव अहम् उपहास्यतां गमिष्यामि। अत्र उपमालङ्कारः अस्ति, अहम् उद्बाहुः वामनः इव उपहास्यतां गमिष्यामि। यथा वामनः मन्दः नाम किमुक्तमासीत्? मूढः अल्पज्ञः इत्यर्थः। अहं मूढः कवियशः प्रार्थी मूढः सनपि कवियशः प्रार्थी कवेः यत् यशः तादृश यशसः प्रार्थी तादृश सन अहं वामनः इव उपहास्यतां गमिष्यामि। यथा वामनः खर्वः जनः वामनः नाम खर्वः ह्रस्वः इत्यर्थः। तादृशः जनः प्रांशुलभ्य फले प्रांशुना उन्नतजनेन लभ्ये फले प्रांशुना लभ्यम् इति प्रांशुलभ्यं प्रांशु इत्यस्य उन्नतः इत्यर्थः। उन्नतपुरुषेण लभ्यम् इति उन्नतपुरुषलभ्यं तस्मिन् उन्नतपुरुषलभ्ये फले लोभाद् उद्बाहुरिव उद्गतौ बाहु यस्य सः उद्बाहुः नाम उपरिकृत बाहुः हस्तः येन सः उद्बाहुः तादृशः वामनः इव। यथा वामनः उन्नत प्रदेशे स्थितं फलम् आहर्तुमिच्छन् उपहास्यतां गच्छति तद्वत् अहमपि कवियशः प्रार्थी सन् उपहास्यतां गमिष्यामि इति श्लोकस्य अर्थः। मन्दः कवियशः प्रार्थी गमिष्यामि उपहास्यतां प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः। काव्य निर्माणेन जातं तत् प्रार्थनाशीलः महाकवि कालिदासः उपहास्यतां गमिष्यति। अवगतम्? उद्बाहुः नाम उद्गतो बाहु यस्य सः सः उद्बाहुः। अत्रापि एवं परिवर्तनं भवितुमर्हति।
अत्र कथं परिवर्तनं भवति? कर्मणि कथं भवति? मन्देन कवि यशः प्रार्थिना हम्म, प्रांशुलभ्य फले लोभात् उद्बाहुना वामनेन इव उपहास्यता गमिष्यते। हम्म, उपहास्यता गमिष्यते। पुनः उच्यताम्। मन्देन कवि यशः प्रार्थिना प्रांशुलभ्य फले लोभात् उद्बाहुना वामनेन इव उपहास्यता गमिष्यते। गमिष्यते। गमयसि हाँ, मूर्धनस्य यफला तय इकार। कर्मणि किं भवति? अत्र गम् धातुः अस्ति, ततः परं यत् आगच्छति, गम्यते इति भवति, तस्य तत्रैव लृट् लकारे गम्स्यते इति रूपं भवति, तत्र इडागमः न भवति। अन्यत् सर्वं सम्यक् अस्ति। किं रूपं भवति तर्हि? गम्स्यते गम इकारः मध्ये गमिष्यति। आगच्छति खलु, इकारः न आगच्छति। अन्यत् सर्वमस्ति। अस्तु, सत्रि प्रत्ययान् ल्युट् प्रत्ययान्तेन किं भवति? लुट् प्रत्ययान्ततया विपरिणामः। मन्दः कवि यशः प्रार्थी प्रांशुलभ्ये फले लोभात् उद्बाहुः वामनः इव उपहास्यतयाः गमनं करोमि। मंदः कवियशः प्रार्थी प्रांशुलभ्य फले लोभात् उद्बाहुः वामनः इव उपहास्यतायाः गमनं करोमि। क्षत्रिप्रत्ययान्ततया क्षत्रिप्रत्ययः अत्र भवति, लृट् लकारे भवति, मया उक्तमासीत्। गमनं करिष्यामि इति भवति। किं भवति? मन्दः उच्यतां कवि खलु। यशः प्रार्थी प्रांशुलभ्ये फले लोभात् उद्बाहुः वामनः इव उप उप- उपहास्य उपहास्यतां, उप तावत्पर्यन्तं तु समानमेव। उपहास्यतां हम्म, गच्छन्। गच्छन् कथं भवति? लट् लकारः अस्ति, किं गच्छन् भवति? न न न किं भवति महोदय तर्हि भविष्यत्काले? अत्र गमिष्यन् इति भवति। गमिष्यन् भवामि। कालिदासः कथयति, अहं भवामि। कर्मणि समास कथं भवति? गम्यमानः भवति वा? कथं? चिन्त्यतां किञ्चित्।
एतत् कर्मणि अस्ति। मन्देन कवि यशः प्रार्थिना प्रांशुलभ्ये फले लोभात् उद्बाहुना वामनेन इव उपो उपहास्यता गम्यमाना गम्यमाना इति कथं भवति? अत्रापि तथैव पूर्ववत् प्रमादः। लट् लकारः नास्ति खलु? लीट् लकारि कथं रूपं भवति? कथं भवति चिन्त्यताम्। अत्र गमिष्यन्ति जातं, तर्हि अत्र एतत् गमिष्य गमिष्यमाणः इकारः न भवति तर्हि गमष्यमाण गमष्यमाण गमिष्यमाणाः। गमिष्यमाणा यतोहि उपहास्यत इति स्त्रियाम् अस्ति, तर्हि तस्यैव विशेषणं कर्मणि गमिष्यमाणा अस्ति वा विद्यते। भविष्यति। एवं अत्रापि अनियर् प्रत्ययः भवति खलु। तब्यत् प्रत्यय अनियर् प्रत्ययः भवति। मंदेन कवियश प्रार्थिना पांशुलभ्य फले लोभात् उद्बाहुना वामनेन इव उपहास्यता किं भवति? गम्यमाना गंतव्या गमनीया गम्या वा भविष्यति। एवं अपरः अस्ति अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मनोवज्र समुत्कीर्णे सूत्रस्येवास्ति मे गतिः। अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः कृतवाग्द्वारे अस्मिन् वंशे मनो वज्र समुत्कीर्णे मनो सूत्रस्य इव मे गतिः अस्ति। अयम् अन्वयः। वज्र समुत्कीर्णे सूत्रस्य इव अस्ति मे गतिः इति सन्धिच्छेदः। वंशेऽस्मिन् अत्रापि वंशे अस्मिन् अत्र किं भवति? पदान्ते यदि एकारः तिष्ठति उत ओकारः तिष्ठति ततः परं यदि अकारः ह्रस्वः अकारः तिष्ठति तर्हि तस्य अकारस्य लोपो भवति। अतएव अत्र पदान्ते वंशे इति एकारान्तं पदमासीत्, तर्हि पदान्तारः अस्ति ततः परम् अकारः अस्ति, अतः अकारस्य लोपः जातः। वंशेऽस्मिन् एवं जातः। वंशेऽस्मिन् पूर्वसूरिभिः कृतः वागेव द्वारम् इति वाग्द्वारं कृतं वाग्द्वारं यस्य सः कृतवाग्द्वारः नाम उद्घाटितमुखः वा उन्मोचितमुखः। एवं वंशस्य विशेषणमस्ति इदम्। अतः कृतवाग्द्वारे वंशे कैः कृतं वाग्द्वारम् इति चेत् पूर्वसूरिभिः।
राम वाल्मीकि प्रभृतिभिः रामवंशम् आश्रित्य रामायणादि काव्यं रचितवान् महर्षि वाल्मीकिः। अतः अस्य वंशस्य उन्मोचित मुख तेन अस्य वंशस्य मुखद्वारम् उन्मोचितमस्ति। यतोहि तस्मिन् विषये तेन काव्यम् आदौ रचितमस्ति। यथा अस्माभिः दृश्यते एकस्मिन् विषये एव यदि कश्चित् कार्यं कृतवान् प्राक् एम्फिल् इत्येतत् PhD इत्यादि एतत् सर्वं कृतवान् चेत् तस्मिन् विषये पुनः अस्माभिः क्रियते अग्रिमभागे कार्यं क्रियते चेत् लाभः भवति बहु। तस्मात् प्राक्तनात् बहु किम् अतएव सः किं वदति यत् पूर्वसूरिभिः वाल्मीकि प्रभृतिभिः अस्मिन् वंशे अयञ्च वंशः कृतवाग्द्वारः तैः कृतवाग्द्वारः नाम उन्मोचितमुखः। आदौ यदा मार्गः उन्मोचितः अस्ति तर्हि तस्मिन् मार्गे गमनं क्लेशकरं न भवति। तथा उच्यते अथवा कृतवाग्द्वारे अस्मिन् वंशे पूर्वसूरिभिः कृतवाग्द्वारे अस्मिन् वंशे वज्रसमुत्कीर्णे मणौ सूत्रस्य इव मे गतिः अस्ति। वज्रेण समुत्कीर्णः इति वज्रसमुत्कीर्णः तादृश वज्रसमुत्कीर्णे मणौ यथा सूत्रस्य गतिः भवति तद्वत् मम गतिः अस्ति तद्वत् मम गतिः सरला अस्ति इति तात्पर्यम्। किं कथयति? वज्र इत्यस्य वज्रेण समुत्कीर्णः इति वज्रसमुत्कीर्णः तस्मिन् वज्रसमुत्कीर्णे नाम वज्रसमुत्कीर्णं नाम वज्र इत्यस्य सूची इत्यर्थः। तेन समुत्कीर्णे मणौ यथा सूत्रस्य गतिः भवति तद्वदेव मम गतिः सरला अस्ति इति तात्पर्यम्। মানে ওই যে যখন আমরা মালা তৈরি করি সেই মণিতে যখন সুচটা ভিতরে ঢুকিয়ে দিই তারপরে সুচের মাধ্যমে যখন আমরা সুতোটা নিয়ে যাই সেই সুতোটা নিয়ে যাওয়ার জন্য কত সহজ পদ্ধতি বা কত কম সময়ের মধ্যে সরলভাবে আমরা নিয়ে যেতে পারি। ঠিক তেমনি এখানেও মহাকবি কালিদাস বলছেন কি যে যে এখানে হচ্ছে পূর্বসূরি বাল্মীকি প্রভৃতির দ্বারা রামায়ণ আদি গ্রন্থ রচনা করে এই বংশের যে আদি কাব্য তা রচনা করা হয়ে গেছে। এরপরে সেখানে যেন আমার কাজটা হচ্ছে কি সূত্রের মতো, যেমন মালা তৈরি করার সময় মণির ভিতরে সূত্র বজ্রের দ্বারা সমুৎকীর্ণ মণির ভিতরে সূত্র যেরকম সুতো যেরকম ভাবে চলে যায় ঠিক তেমনি আমার কাজ। এটা তিনি তার সেই এই নিজের অহংকারতার পরিচয় দিয়ে এটা বলছেন। অথবা কৃতবাগ্বারে বংশেস্মিन् পূর্বসূরিभिः মনো বজ্র সমুৎকীর্ণে সূত্রস্যেব अस्ति मे গতিঃ। শ্লোকের অর্থ বোঝা গেছে? अस्य कर्मणि कथं भवति तर्हि? एकत्रैव परिवर्तनं भवति, गतिः अस्ति इत्यत्र। कर्मणि
पूर्वसूरिभिः कृतभागद्वारे अस्मिन् वंशे वज्रसमुत्कीर्णे मनो सूत्रस्यैव मे मम गतिः अस्ति गतिना भूयते। एवं खलु अस्यैव परिवर्तनं सर्वत्र भवति। गतिना भूयते, गतिः गतिः सन्ति अस्ति, सन्ति भवति। अस् धातोः किं भवति? शत्रुप्रत्यये सन इति भवति। स्त्रियां सन्ति, क्लीवलिङ्गे सत् इति भवति। अथवा कृतवाग्दारे वंशेऽस्मिन् पूर्वसूरिभिः मनोवज्र समुत्कीर्णे सूत्रस्यैवास्ति मे गतिः। सरलः श्लोकः अस्ति। तथा वज्रेण समुत्कीर्णे वज्रं नाम वज्र इत्यस्य सूचि इत्यर्थः। समुत्कीर्णं नाम विद्धम्। अस्तु, ततः परमस्ति सोहम् आजन्म शुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्। इतः परस्मिन् दशम श्लोके मन्ये रघूणाम् अन्वयं वक्ष्ये इति एवं वाक्यमस्ति। नवम श्लोके रघूणाम् अन्वयं वक्ष्ये तनुवाक् विभवसन् इतः आरभ्य अयं श्लोकः चतुर्थः अस्ति। पंचम श्लोकः अस्ति। इतः पंचम श्लोकात् आरभ्य नवम श्लोकं यावत् सर्वेषां श्लोकानाम् एकवाक्यता भवति। तत्र रघूणाम् अन्वयं वक्ष्ये इत्यत्र रघूणाम् इति अधुना एतत् सर्वम् आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् इतः परमस्ति यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा अपराधदण्डानां यथा कालप्रबोधिनां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेदिनां शैशवेभ्यस्तविद्यानां यौवने विषयैषीणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजां रघूणाम्। तादृश रघूणाम् अन्वयं वक्ष्ये। अन्वयं नाम कूलम् इति अग्रिम श्लोकेन अंतिम श्लोकेन अन्वयः। एतेषां समेषां श्लोकानाम् अंतिम श्लोकेन सह एकवाक्यता भवति। तत्र उच्यते किं रघूणाम् अन्वयं वक्ष्ये इति। रघूणाम् अन्वयं वक्ष्ये इति अत्र आनीयते तस्मात्। तर्हि सः अहम्, अहं सः। कालिदासः किं वदति? अहं सः, तादृशः अहं। कीदृशः? यस्य वज्रसमुत्कीर्णे मनोसूत्रस्यैव गतिः अस्ति तादृशः अहं। मन्दः उपहास्यतां गमिष्यामि तादृशः अहम्। एतादृशः सः अहम् आजन्म शुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् रघूणाम् अन्वयं वक्ष्ये। तर्हि अत्र रघूणाम् इति विशेष्यपदमस्ति, तस्यैव विशेषणमस्ति आजन्म शुद्धानाम्। आजन्म शुद्धानाम्। तर्हि आजन्म शुद्धानाम् इति अस्ति। जन्मनः आ इति आजन्म। आंग इति कश्चित् उपसर्गः अस्ति आंग। तस्य मर्यादा इत्यर्थः अपि अस्ति, अपि च अभिविधिः इत्यपि अर्थः अस्ति। मर्यादा इत्यस्य कः अर्थः? तर्हि तेन विना मर्यादा इति उच्यते। ग्रन्थकारैः तेन विना मर्यादा इति उच्यते। तेन सह अभिविधिः। यथा आंग इत्यस्य तर्हि अर्थद्वयं प्राप्तमस्ति, मर्यादा अपि च अभिविधिः। मर्यादा नाम तेन विना मर्यादा, तेन सह अभिविधिः। पुस्तिकायाम् एतत् सर्वं लेखनीयम्, अन्यथा प्रमादः स्यात्। तर्हि मर्यादा नाम किमुक्तमस्ति? तेन विना। यथा एवं एतादृश आंग इति उपसर्गयोगे यत् विना अपि च येन सह तादृशवाचकात् प्रातिपदिकात् पंचमी विभक्तिः भवति। यथा यदि उच्यते तेन विना, यथा मर्यादा अर्थे आंग इति उपसर्गः अस्ति चेत् तर्हि तादृश उपसर्गयोगे पंचमी विभक्तिः भवति। यथा आबालात्
आबालात् दुष्टः। रावणः कंसः आबालात् दुष्टः। कंसः आबालात् इति न। एवं कंसः आबालात् रावणः आबालात् दुष्टः। नाम अत्र आङ् इति अस्ति आबालात्, अत्र बाल इत्यत्रापि पञ्चमी अस्ति। तर्हि अत्र आङ् इति उपसर्गस्य अभिविधि इत्यर्थः। नाम बालकदशात् आरभ्य सः दुष्टः अस्ति इति अभिविधि। तेन सह बालक अवस्थया सह बाल्यावस्थां स्वीकृत्य सः दुष्टः अस्ति इति। आबालात् रावणः दुष्टः एवं प्रयोगः भवति। तथैव मर्यादा इति अस्ति। आकलिकातायाः वृष्टिः भवति इति उच्यते चेत् तत्र अर्थद्वयमपि भवितुमर्हति। मर्यादा इति अर्थः अस्ति चेत् कलिकातां विहाय सर्वत्र वृष्टिः भवति इति अर्थः। तर्हि तेन विना यत्र मर्यादा अर्थः। मर्यादा नाम तेन विना, तर्हि कलिकातां विना सर्वत्र वृष्टिः भवति इत्युक्ते आकलिकातायाः, कलिकाताः इत्यत्र पञ्चमी अस्ति, आकलिकातायाः वृष्टिः भवति। अवगतम्। एवं आङ् इति उपसर्गस्य मर्यादा इत्यपि अर्थः अस्ति, अपि च अभिविधिः इत्यपि अर्थः अस्ति। मर्यादा इत्यस्य तेन विना इत्यर्थः, अभिविधिः इत्यस्य तेन सह इत्यर्थः। एवं एतादृश आङ् इति उपसर्गयोगे पञ्चमी विभक्तिः भवति। तादृश पञ्चम्यन्तेन सह आङ् इति उपसर्गस्य च अव्ययीभाव समासोऽपि भवति। अवगतम्। एवं आभ्यः इत्यपि भवति, आबालम् इत्यपि भवति। अत्र तथैव समासः अस्ति। जन्मनः आ इति आजन्म, जन्मनः आ इति आजन्म। अव्ययीभाव समासे किं भवति? अव्ययत्वं भवति। तर्हि जन्मनः आ इति आजन्म नाम जन्म प्रभृति, जन्म स्वीकृत्य, जन्म प्रभृति अभिव्याप्य किमस्ति? शुद्धाः। आजन्म शुद्धाः ये ते आजन्म शुद्धाः। नाम जन्म अभिव्याप्य ये शुद्धाः, नाम जन्मनः प्राक् एव तेषां संस्कारादिकं सर्वं भवति, अतः शुद्धाः इति उच्यते। शुद्धाः नाम ये षोडश संस्काराः भवन्ति ते तैः संस्कारैः संस्कृताः इति आजन्म शुद्धाः। तेषाम् आजन्म शुद्धानां के ते? रघवः, रघुवंशीयाः आजन्म शुद्धाः। अपि च ते पुनः कीदृशाः इति चेत् आफलोदय कर्माणः, तस्यैव षष्ठी बहुवचने कर्मणां। फलस्य उदयः, फलोदयः नाम फलस्य प्राप्तिः परिसमाप्तिः इति फलोदयः। फलोदयात् आ इति आफलोदयम्। आफलोदयं कर्म येषान्ते आफलोदय कर्माणः तेषाम् आफलोदय कर्मणां। नाम फल निष्पत्ति पर्यन्तं यैः कर्माचरणं क्रियते, आचर्यते। फल निष्पत्ति पर्यन्तं यैः कर्म आचर्यते ते आफलोदय कर्माणः तेषाम् आफलोदय कर्मणां रघूणाम् अन्वयं वंशं वक्ष्ये अहं कथयिष्यामि। ते पुनः कीदृशः? तर्हि आसमुद्र क्षितिशानाम्। ईशा इति क्षितिशाः नाम क्षिति नाम पृथिवी, पृथिवीश्वराः, ईश्वर राजानः इत्यर्थः। समुद्रात् आ इति आसमुद्रं नाम समुद्रं, समुद्रात् प्राक्, अत्र मर्यादा अर्थे अस्ति। आसमुद्रं नाम अत्र समुद्रात् प्राक् इति। समुद्रात् आ इति आसमुद्रम्, आसमुद्रं क्षितिशाः ते आसमुद्र क्षितिशाः नाम समुद्रात् प्राक् पर्यन्तं येषां राज्यविस्तारः ते आसमुद्र क्षितिशाः रघुवंशीयाः। पुनः कीदृशाः ते? आनाक रथवर्त्मनाम्। आनाक, नाकात् आ इति आनाक, आनाकं रथवर्त्म येषान्ते आनाक रथवर्त्मानः तेषाम् आनाक रथवर्त्मनाम्। नाम
रथस्य चक्रम तेषां कियत् पर्यन्तं गच्छति इति चेत् नाक स्वर्ग, नाक इत्यस्य स्वर्गः इत्यर्थः, तर्हि नाक पर्यन्तं तादृशानां रघूणाम् अन्वयं वक्ष्ये इति अग्रे उच्यते। अन्वयं नाम वंश, तादृशकुलम् अहं वक्ष्ये, अहं कथयिष्यामि। तर्हि सः अहम् इतः पूर्वं यैः श्लोकैः कालिदासः स्वकीय दशाम् उक्तवान्, तादृशः अधुना वदति तादृशः अहम् एतादृश रघूणां कुलं वक्ष्ये इति कथयिष्यामि इत्यर्थः। अवगतः श्लोकः अयम्? सोहम आजन्म शुद्धानाम आफलोदयकरणाम असमुद्र क्षितिशानाम अनाकरथवर्त्मनाम गुणाम अन्वयं वक्ष्ये। अत्र क्षितिशा आश्रम क्षितिशाः आसमुद्रम् इत्यत्र मर्यादार्थोऽपि भवितुमर्हति, अभिविधि भवितुमर्हति, समुद्रपर्यन्तं समुद्रमपि इत्यपि अर्थः भवति। तर्हि समुद्रे अपि येषां राज्यविस्तारः आसीत्, तादृशानां रघूणाम् अन्वयं वक्ष्ये इत्यपि अर्थः भवति। इतः परमस्ति अत्र एवं ये विचाराः उच्यन्ते परीक्षायां सर्वं तिष्ठन्ति, नाम स्थास्यन्ति इति मनसि स्थापयन्तु। अत्र आङ् इति विषये उक्तमस्ति, इति परीक्षायाम् आङ् इति विषयः अपि आगच्छति। एतावत्पर्यन्तं यावत् पाठितमस्ति, यः विषयः उक्तः अस्ति तेषु सर्वेषु अपि प्रश्नः भवति, शताङ्कस्य प्रश्नपत्रं करणीयमिति। यथा किमस्ति, यथा विधि हुताग्नीनां, यथा कामार्चितार्थिनां, यथा अपराधदण्डानां, यथा काल प्रबोधिनां, अनेनापि रघूणाम् अन्वयं वक्ष्ये इत्यत्र अन्वयः। यथा यथा इति इत्यत्रापि यथा नाम विधिं, यथा विधि हुताग्निना ते कीदृशः, यथा विधि हुताग्नयः। यथा विधि नाम विधिम् अनतिक्रम्य इति यथा विधि, अनतिक्रम्यार्थे यथा शब्दः विद्यते तादृश यथा शब्देन समासः भवति, अव्ययीभाव समासः भवति। यथा शक्ति अस्माभिः उच्यते न, यथा शक्तिं, यथा साध्यं, यथा शक्ति क्रियते, यथा शक्ति इति नपुंसकलिङ्गि, तद्वत् यथा विधि अनतिक्रम्य इति यथा विधि, यथा विधि हुतः अग्निः यैः ते हुताग्नयः। यथा विधि हुताग्निः इति यथा विधि हुताग्निः, हुताग्नयः इति यथा विधि हुताग्नयः। हुतं नाम हुदानादनयोः इति धातुः अस्ति। अर्थः अस्ति
हुत इत्यस्य तर्पणम् इत्यर्थः। तर्हि यथा विधि विधिम् अनतिक्रम्य विधिम् अनतिरिच्य नाम विधि यथा विधि अस्ति तादृश विधिं परिपाल्य अग्निः हुतः तर्पितः यैः ते यथा विधि हुताग्नयः तेषां यथा विधि हुताग्नीनां नाम विधिम् अनतिक्रम्य विधिम् अपरित्यज्य ये अग्नेः तर्पणं कृतवान् अग्निं हुतवान् ते यथाविधि नः। अपि च पुनः कीदृशः यथा कामार्थितार्थिनां कामम् अनतिक्रम्य इति यथा कामं अर्चिताः इति यथा कामार्चिताः च अर्थिनः इति यथा कामार्चितार्थिनः तेषां यथा कामार्चितार्थिनां नाम कामम् अनतिक्रम्य यावद् इष्टमस्ति तादृशेन इष्टेन एव अर्चितं पूजितं अर्थी नाम प्रार्थी यः प्रार्थयते सः अर्थी इति उच्यते। अर्थिनः यावद् इष्टमस्ति तादृशेन इष्टेन पूजितः अस्ति सः अर्थी। कैः पूजितः अस्ति इति चेत् रघुवंशीयैः पूजितः अस्ति। अतः रघुवंशीयाः यथा कामार्चितार्थिनः तेषां यथा कामार्चितार्थिनाम् अवगतम्। यावद् इष्टमस्ति तादृश इष्टेन एव पूजितः अस्ति सः अर्थी यैः ते यथा कामार्चितार्थिनः। तर्हि तादृशः रघुवंशीयः कीदृशः यथा कामार्चितार्थिनः মানে যে অর্থী আর কি প্রার্থী সে যতটা চেয়েছে সে ততটা দিয়েই তাকে সন্তুষ্ট করেছে অর্চিত করেছে মানে পূজিত করেছে। তার জন্য রঘুবংশীয়রা কিরকম यथा कामार्चितार्थिनः। আবার কি यथापराधदण्डानाम् अपराधम् अनतिक्रम्य इति यथापराधम् दण्डः येषान्ते यथापराधदण्डाः नाम अपराधम् अनतिक्रम्य दण्डदानं यैः क्रियते যতটা অপরাধ সে ততটাই শাস্তি তার থেকে বেশিও দেবে না কমও নয়। इति यथापराधदण्डाः। अपि च किं यथा काल प्रबोधिनां यथा कालम् अनतिक्रम्य इति यथा कालं प्रबोधिनः इति यथा काल प्रबोधिनः तेषां यथा काल प्रबोधिनां प्रबोधनशीलानां जागरूकाः तेषां মানে সময়ে यथाकाल काल যখন ঘুম থেকে ওঠার সময় ব্রাহ্ম মুহূর্ত সেই সময়ে যারা উঠে পড়ে সেরকম के रघूनाम अन्वयम तादृशानां रघूनाम अन्वयम बक्षे। यथा विधि हुताग्नयः के रघुवंशीयाः यथा कामर्चितार्थिनः रघुवंशीयाः यथा पराधदण्डाः रघुवंशीयाः यथा काल प्रबोधिनः रघुवंशीयाः तेषां यथा काल प्रबोधिनां यथा पराधदण्डानां यथा विधि हुताग्निनां यथा कामर्चितार्थिनां रघूनाम अन्वयम बक्षे इति श्लोकार्थः। श्लोकार्थः अवगतः?
इतः परमस्ति त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां इतः परं यथाक्रमं रघूणाम् अन्वयं वक्ष्ये। तर्हि ते कीदृशाः त्यागाय संभृतार्थाः, तेषां त्यागाय संभृतार्थानां संभृतः एकीकृतः अर्थः धनं यैः ते संभृतार्थाः। ते संभृतार्थाः किमर्थं त्यागाय, ते धनसञ्चयं कृतवन्तः किमर्थं त्यागाय एव। सत्याय मितभाषिणां, मितं भाषणशीलाः स्वल्पं भाषन्ते ये ते मितभाषिणः, ते किं कुर्वन्ति, सत्याय सत्यरक्षणाय स्वल्पमेव भाषन्ते। अतः सत्याय मितभाषिणां त्यागाय संभृतार्थानाम्, अत्र सर्वत्रापि तादर्थ्य चतुर्थी अस्ति। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां, ते युद्धं विजिगीषवः किमर्थं, तर्हि यशसे। अन्यत्र अन्ये राजानः किं कुर्वन्ति, युद्धं कथं कुर्वन्ति, धनलाभाय शत्रुदमनाय एतेषां, परन्तु एते युद्धे किमर्थं युद्धं कृतवन्तः, यशसे। युद्धात् क्षत्रियाणां युद्धमेव यशः, अतः यशसे विजिगीषवः एते राजानः। अतः उच्यते यशसे विजिगीषूणाम्। अपि च प्रजायै गृहमेधिनां, गृहं, गृह इत्यस्य दाराः इत्यर्थः, भार्या इत्यर्थः। गृहं मेधितुं शीलं येषां ते गृहमेधिनः, तेषां गृहमेधिनां दार ग्रहीत्रीणां किमर्थं ते दार परिग्रहणं कुर्वन्ति इति चेत् प्रजायै, प्रजानां सन्तानः सन्तानाय ते दार परिग्रहणं कुर्वन्ति स्म। तादृशानां रघूणाम् अन्वयं वक्ष्ये। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां रघूणाम् अन्वयं वक्ष्ये इति श्लोकस्य सामान्य अर्थः। अस्तु, इतः परं परस्मिन् सप्ताहे भवति, नाम बृहस्पतिवासरे गुरुवासरे भवति। अत्र आदिमः श्लोकः अस्ति किम्, अत्र एकं पश्यतु, वागर्थाविव सम्पृक्तौ। अत्र वागर्थाविव इति बहुत्र एवं तत्र प्रश्नः पृच्छ्यते, यत् वागर्थाविव इत्यत्र वाक् च अर्थश्चेति वागर्थौ एवं समासः कृतः अस्ति। अत्र शब्दार्थो इत्यपि भवितुमर्हति खलु, तर्हि वागर्थो इति कथं कृतम्? शब्दार्थो इत्यपि भवितुमर्हति, छन्दभङ्गोऽपि नास्ति। इंटरव्यू এরকম কোশ্চেন জিজ্ঞেস করানো যাবে, যে ভাগার্থাবিব এখানে শব্দার্থও ইব এরকম তো করতে পারতো। शब्दार्थाविव संपृक्तो, सब জায়গায় তো শব্দার্থ নিত্য সম্বন্ধ, সিদ্ধ শব্দার্থ সম্বন্ধে নিত্য শব্দার্থ সম্বন্ধ এরকমই করা আছে, তাহলে ভাগার্থ কেন করা হয়েছে? বকারেণ ব্রহ্ম স্বরূপম লভ্যতে। শব্দার্থ সম্পূর্ণ শ্লোক, এই সম্পূর্ণ শ্লোকটাই হচ্ছে মঙ্গল স্বরূপ, তার জন্য বকার ব্রহ্মের স্বরূপ এরকম প্রথমে মঙ্গলাচরণের জন্য করেছে এরকম তো বলার দরকার নেই। সম্পূর্ণ শ্লোকেই মঙ্গল স্বরূপ। তো বাক শব্দ যেহেতু স্ত্রীলিঙ্গে, আর এখানে পার্বতী পরমেশ্বরও যেহেতু পার্বতী প্রথমে স্ত্রীলিঙ্গে আছে, তো সেই জন্যই এখানে কিন্তু সেই স্ত্রীত্ব বোঝানোর জন্যই, তাদের দাম্পত্য অর্থ বোঝানোর জন্যই এখানে স্ত্রীলিঙ্গ শব্দের ব্যবহার করেছেন। এটাই তো কালিদাসের মাহাত্ম্য। এই জন্যই এখানে স্ত্রীলিঙ্গ শব্দ যাতে হয়
তার জন্যই বাক শব্দ দিয়েছে। শব্দের বাচক অন্য কোনো পর্যায়বাচক আর শব্দ নেই যেটা স্ত্রীলিঙ্গে। তার জন্য বাগরথা বিব সম্পৃক্ত এরকম বাক শব্দ স্ত্রীলিঙ্গে আছে। ঠিক আছে, আর অতটা পর্যন্ত রইলো। ঠিক আছে, আমি একটু প্রেজেন্ট করে নিই। কে কে ছিল আজকে? কি মহোদয়? কে কে ছিল? 4 জন না 3 জন? বর্গে অহম জয়শ্রীতি দেবিকা মহোদয়। तीसरा है वो हलू দীপান্বিতা দীপান্বিতা আছে না? आम अस्तु तर्हि अस्तु गन्तुमर्हन्ति। वर्गः समाप्यते अत्रैव।